शिक्षां प्रवक्ष्यामि बालनीयं मतं यथा शास्त्रानुपूर्वं तद्विद्यात् यथोक्तं लोकवेदयोः प्रसिद्धमपि शब्दार्थम् अविज्ञातमबुद्धिभिः पुनरव्यक्तिकरिष्यामि वाच उच्चारणे विधिं त्रिषष्टिश्चतुष्षष्टिर्वा वर्णाः शम्भुमते मताः प्रकृते संस्कृते चापि स्वयं प्रोक्ताः स्वयंभुवा स्वरा विंशतिरेकश्च स्पर्शानां पञ्चविंशति यादयश्च स्मृताः चत्वारश्च यमा स्मृताः अनुस्वारो विसर्गश्च अहका अहपौ चापि पराश्रितौ दुष्पृष्टश्चेति विज्ञेयो लिकारः प्लुत एव च आत्मा बुद्ध्यासमित्यर्थान् मनो युङ्क्ते विवक्षया मनः कायाग्निमाहन्ति सा प्रेरयति मारुतं मारुतस्तु रसिचरन् मन्त्रं जनयति स्वरं प्रातः श्रवणयोगं तं छन्दो गायत्रीमाश्रितं कण्ठे माद्यं दिनयुगं मध्यमं द्रष्टुभानुगं तारं दार्त्ये शवनं श्रेष्ठं जागतानुगं सोदीर्णो मूर्ध्निविहतो वक्त्रमापद्य मारुतः वर्णान् जनयते तेषां विभागः पञ्चधा स्मृतः स्वरतः कालतः स्थानात् प्रयत्नानुप्रदानतः इति वर्णविदः प्राहुर्निपुणं तन्निबोधत उदात्तश्चानुदात्तश्च स्वरितश्च स्वरास्त्रयः ह्रस्वो दीर्घप्लुत इति कालतो नियमा अचि उदात्ते निषाद गान्धारौ अनुदात्तर्षभदैवतौ स्वरित प्रभवा हेते षडज मध्यम पञ्चमाः अष्टौ स्थानानि वर्णानां मुरः कण्ठः शिरस्तथा जिह्वामूलं च दन्ताश्च नासिकोष्ठौ शतालु च ओभावश्च वृत्तिश्च सस्सारेव एव च जिह्वामूलमुपत्मा च गतिरष्टविधो स्मरः यद्यो भावप्रसन्ध्यानामुगारादिपरं वदं स्वरान्तदादृशं विद्यात् यन्यद्व्यक्तमूष्मणः।